ओम श्री गुरुभ्यो नमः। श्री महागणाधिपतये नमः। हरि ओम। अद्य वयं तैत्तिरीय उपनिषत् अंतर्गत छन्दस्सूक्तस्य पठनं कुर्मः। ओम यश्छन्दसामशभो विश्वरूपः छन्दोभ्योऽध्यमृतात् संबभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रवं ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाया आवहन्ति वितन्वाना कुर्वाणा चीरमात्मनः वासागुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह लोमशां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा यशोजने सानि स्वाहा श्रेयान्वस्यशोसानि स्वाहा तन्त्वा भगप्रविश स्वाहा समाभगप्रविशानि स्वाहा तस्मिन् सहस्रशाखे निभगाहन्त्वयिमृगे स्वाहा यथापः प्रभतायन्ति यथा मासा अहर्जरम् एवं मां ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाभाहि प्रमापद्य स्वाहा। हरिः ओम्। अस्मिन् छन्दस्सूक्ते एकः मुख्यविशेषः अस्ति। विद्यालयेषु महाविश्वविद्यालयेषु वा विश्वविद्यालयेषु वा छात्राणां संख्या वृद्धिः यथा भवेत् तदर्थम् एकः उपायः एकः उपासना क्रमः अत्र प्रस्तूयते। सर्वेभ्यः कोणेभ्यः सर्वेभ्यः प्रान्तेभ्यः नानाप्रकारकाः छात्राः मां प्रति आगच्छन्तु इति प्रतिदिनम् आचार्यः वा अथवा अध्यापकः वा अथवा यः कुलगुरुः भवति सः वा प्रतिदिनं छात्राणां संख्याभिवृद्धये तत्र होमं करोति, हवनं करोति। तेन सर्वेभ्यः प्रान्तेभ्यः पठनार्थं ब्रह्मचारिणः आगच्छन्ति। अतः इदं सूक्तं प्रतिदिनं सर्वेषु विश्वविद्यालयेषु सर्वेषु महाविद्यालयेषु सर्वेषु विद्यालयेषु च पठनीयमस्ति। विशेषरूपेण इदं सूक्तं तत्रत्यैः आचार्यैः यदि पठ्यते चेत् छात्राः नागच्छन्ति, छात्राः न पठन्ति, छात्राः न प्रविशन्ति इति प्रश्नः एव न उदेति। सर्वेभ्यः प्रान्तेभ्यः छात्राः धावम् आगच्छन्ति इत्यत्र नास्ति संशयः। अतः वयमपि प्रार्थनां कुर्मः तत्र अनेन सूक्तेन अस्माकं छात्राः विविधप्रान्तेभ्यः विविध कोणेभ्यः विविधप्रकारकाः विविधमनस्काः छात्राः ब्रह्मचारिणश्च अस्माकं महाविद्यालयं प्रति आगच्छन्तु, अत्र पठन्तु इति तत्र उपनिषत् सूक्तमाध्यमेन देवघरस्थित बाबा वैद्यनाथं वयं प्रार्थयामहे। सर्वेभ्यः शुभं मङ्गलं च भवतु। नमो नमः। धन्यवादाः।